अथातस्सिराव्यधविधिमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। मधुरं लवणं किञ्चित् अशीतोष्णमसंहतम् पद्मेन्द्रगोपहेमावि शशलोहितलोहितम् मधुरं लवणं किञ्चिदशीतोष्णमसंहतम् पद्मेन्द्रगोपहेमावि शशलोहितलोहितम् मधुरं लवणं किञ्चिदशीतोष्णमसंहतम् पद्मेन्द्रगोपहेमावि शशलोहितलोहितम् मधुरं लवणं किञ्चिदशीतोष्णमसंहतम् पद्मेन्द्रगोपहेमावि शशलोहितलोहितम् लोहितं प्रभवः शुद्धं तनोस्तेनैव च स्थितिः तत्पित्तश्लेष्मलैः प्रायः दूष्यते कुरुते ततः लोहितं प्रभवः शुद्धं तनोस्तेनैव च स्थितिः तत्पित्तश्लेष्मलैः प्रायो दूष्यते कुरुते ततः लोहितं प्रभवः शुद्धं तनोस्तेनैव च स्थितिः तत्पित्तश्लेष्मलैः प्रायो दूष्यते कुरुते ततः लोहितं प्रभवः शुद्धं तनोस्तेनैव च स्थितिः तत्पित्तश्लेष्मलैः प्रायो दूष्यते कुरुते ततः विसर्पविद्रधिप्लीह गुल्माग्निसदनज्वरान् मुखनेत्रशिरोरोगमदत्रिड्लवणास्यताः विसर्पविद्रधिप्लीह गुल्माग्निसदनज्वरान् मुखनेत्रशिरोरोगमदत्रिड्लवणास्यताः विसर्पविद्रधिप्लीह गुल्माग्निसदनज्वरान् मुखनेत्रशिरोरोगमदत्रिड्लवणास्यताः विसर्पविद्रधिप्लीह गुल्माग्निसदनज्वरान् मुखनेत्रशिरोरोगमदत्रिड्लवणास्यताः कुष्ठवातास्रपित्तास्रकट्वं लोद्गिरणभ्रमान् शीतोष्णस्निग्धरूक्षाद्यैः उपक्रान्ताश्च ये गदाः कुष्ठवातास्रपित्तास्रकट्वं लोद्गिरणभ्रमान् शीतोष्णस्निग्धरूक्षाद्यैरुपक्रान्ताश्च ये गदाः कुष्ठवातास्रपित्तास्रकट्वं लोद्गिरणभ्रमान् शीतोष्णस्निग्धरूक्षाद्यैरुपक्रान्ताश्च ये गदाः कुष्ठवातास्रपित्तास्रकट्वं लोद्गिरणभ्रमान् शीतोष्णस्निग्धरूक्षाद्यैरुपक्रान्ताश्च ये गदाः सम्यक् साध्या न सिद्ध्यन्ति ते च रक्तप्रकोपजाः तेषु स्रावयितुं रक्तम् उद्रिक्तं
उद्रिक्तं व्यधयेत् शिराम् सम्यक् साध्या न सिद्ध्यन्ति ते च रक्तप्रकोपजाः सम्यक् साध्या न सिद्ध्यन्ति ते च रक्तप्रकोपजाः तेषु स्रावयितुं रक्तमुद्रिक्तं व्यधयेत् शिराम् तेषु स्रावयितुं रक्तमुद्रिक्तं व्यधयेत् शिराम् सम्यक् साध्या न सिद्ध्यन्ति ते च रक्तप्रकोपजाः तेषु स्रावयितुं रक्तमुद्रिक्तं व्यधयेत् शिराम् सम्यक् साध्या न सिद्ध्यन्ति ते च रक्तप्रकोपजाः तेषु स्रावयितुं रक्तमुद्रिक्तं व्यधयेत् शिराम् न तु न षोडशातीत सप्तत्यब्दश्रुतासृजाम् स्वेदितानिलरोगिणाम् न तु न षोडशातीत सप्तत्यब्दश्रुतासृजाम् न तु न षोडशातीत सप्तत्यब्दश्रुतासृजाम् अस्निग्धा स्वेदितात्यर्थस्वेदितानिलरोगिणाम् अस्निग्धा स्वेदितात्यर्थस्वेदितानिलरोगिणाम् न तु न षोडशातीत सप्तत्यब्दश्रुतासृजाम् अस्निग्धा स्वेदितात्यर्थस्वेदितानिलरोगिणाम् न तु न षोडशातीत सप्तत्यब्दश्रुतासृजाम् अस्निग्धा स्वेदितात्यर्थस्वेदितानिलरोगिणाम् गर्भिणी सूतिकाजीर्णपित्ताश्रश्वासकासिनाम् अतिसारोदरच्छर्दि पाण्डुसर्वाङ्गशोभिनाम् गर्भिणी सूतिकाजीर्णपित्ताश्रश्वासकासिनाम् गर्भिणी सूतिकाजीर्णपित्ताश्रश्वासकासिनाम् अतिसारोदरच्छर्दि पाण्डुसर्वाङ्गशोभिनाम् अतिसारोदरच्छर्दि पाण्डुसर्वाङ्गशोभिनाम् गर्भिणी सूतिकाजीर्णपित्ताश्रश्वासकासिनाम् अतिसारोदरच्छर्दि पाण्डुसर्वाङ्गशोभिनाम् गर्भिणी सूतिकाजीर्णपित्ताश्रश्वासकासिनाम् अतिसारोदरच्छर्दि पाण्डुसर्वाङ्गशोभिनाम् स्नेहपीते प्रयुक्तेषु तथा पञ्चसु कर्मसु नायन्त्रितां शिरां विद्येत् नतिर्यङ्नाप्यनुत्थिताम् स्नेहपीते प्रयुक्तेषु तथा पञ्चसु कर्मसु नायन्त्रितां शिरां विद्येन्नतिर्यङ्नाप्यनुत्थिताम् स्नेहपीते प्रयुक्तेषु तथा पञ्चसु कर्मसु नायन्त्रितां शिरां विद्येन्नतिर्यङ्नाप्यनुत्थिताम् स्नेहपीते प्रयुक्तेषु तथा पञ्चसु कर्मसु नायन्त्रितां शिरां विद्येन्नतिर्यङ्नाप्यनुत्थिताम् नातिशीतोष्णवाताभ्येषु अन्यत्रात्यैकाद्गदात् शिरोनेत्रविकारेषु ललाट्यां मोक्षयेत् शिराम् नातिशीतोष्णवाताभ्येष्वन्यत्रात्यैकाद्गदात् शिरोनेत्रविकारेषु ललाट्यां मोक्षयेत् शिराम्
नातिशीतोष्णवाताभ्रेष्वन्यत्रात्यैकाद्गदात् शिरो नेत्रविकारेषु ललाट्यां मोक्षयेच्छिराम् नातिशीतोष्णवाताभ्रेष्वन्यत्रात्यैकाद्गदात् शिरो नेत्रविकारेषु ललाट्यां मोक्षयेच्छिराम् अपाङ्ग्यामुपनास्यां वा कर्णरोगेषु कर्णजाम् नासारोगेषु नासाग्रे स्थितां नासाललाटयोः अपाङ्ग्यामुपनास्यां वा कर्णरोगेषु कर्णजाम् नासारोगेषु नासाग्रे स्थितां नासाललाटयोः अपाङ्ग्यामुपनास्यां वा कर्णरोगेषु नासारोगेषु नासाग्रे स्थितां नासाललाटयोः अपाङ्ग्यामुपनास्यां वा कर्णरोगेषु नासारोगेषु नासाग्रे स्थितां नासाललाटयोः पीनसे मुखरोगेषु जिह्वौष्ठहनुतालुगाः जत्रूर्ध्वग्रन्थिषु ग्रीवा कर्णशङ्खशिरश्रिताः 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 उरोपाङ्गललाटस्था उन्मादेऽपस्मृतौ पुनः हनुसन्धौ समस्ते वा शिरां भ्रूमध्यगामिनीम् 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 विद्रधौ पार्श्वशूले च पार्श्वकक्षास्तनान्तरे तृतीयकेऽंसयोर्मध्ये स्कन्धस्याधश्चतुर्थके विद्रधौ पार्श्वशूले च पार्श्वकक्षास्तनान्तरे तृतीयकेऽंसयोर्मध्ये स्कन्धस्याधश्चतुर्थके विद्रधौ पार्श्वशूले च पार्श्वकक्षास्तनान्तरे तृतीयकेऽंसयोर्मध्ये स्कन्धस्याधश्चतुर्थके विद्रधौ पार्श्वशूले च पार्श्वकक्षास्तनान्तरे तृतीयकेऽंसयोर्मध्ये स्कन्धस्याधश्चतुर्थके
प्रवाहिकायां शूलिन्यां श्रोणितोऽद्व्यङ्गुले स्थितां शुक्रमेढ्रामये मेढ्रे ऊरुगां गलगण्डयोः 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 गृध्रस्यां जानुनोधस्तात् ऊर्ध्वं वा चतुरङ्गुले इन्द्रबस्तेरधोपच्यां व्यङ्गुले चतुरङ्गुले गृध्रस्यां जानुनोधस्तादूर्ध्वं वा चतुरङ्गुले इन्द्रबस्तेरधोपच्यां व्यङ्गुले चतुरङ्गुले गृध्रस्यां जानुनोधस्तादूर्ध्वं वा चतुरङ्गुले इन्द्रबस्तेरधोपच्यां व्यङ्गुले चतुरङ्गुले गृध्रस्यां जानुनोधस्तादूर्ध्वं वा चतुरङ्गुले इन्द्रबस्तेरधोपच्यां व्यङ्गुले चतुरङ्गुले ऊर्ध्वं गुल्फस्य सख्यर्थौ तथा क्रोष्टुकशीर्षके पाददाहे खुडे हर्षे विपाद्यां वातकण्टके ऊर्ध्वं गुल्फस्य सख्यर्थौ तथा क्रोष्टुकशीर्षके पाददाहे खुडे हर्षे विपाद्यां वातकण्टके ऊर्ध्वं गुल्फस्य सख्यर्थौ तथा क्रोष्टुकशीर्षके पाददाहे खुडे हर्षे विपाद्यां वातकण्टके ऊर्ध्वं गुल्फस्य सख्यर्थौ तथा क्रोष्टुकशीर्षके पाददाहे खुडे हर्षे विपाद्यां वातकण्टके चिप्पे चद्व्यङ्गुले विध्येत् उपरि क्षिप्रमर्मणः गृध्रस्यामिव विश्वाच्यां यथोक्तानामदर्शने चिप्पे चद्व्यङ्गुले विध्येदुपरि क्षिप्रमर्मणः गृध्रस्यामिव विश्वाच्यां यथोक्तानामदर्शने चिप्पे चद्व्यङ्गुले विध्येदुपरि क्षिप्रमर्मणः गृध्रस्यामिव विश्वाच्यां यथोक्तानामदर्शने चिप्पे चद्व्यङ्गुले विध्येदुपरि क्षिप्रमर्मणः गृध्रस्यामिव विश्वाच्यां यथोक्तानामदर्शने मर्महीने यथा सन्ने देशेन्यां व्यधयेत्सिराम् अथ स्निग्धतनुः सज्ज सर्वोपकरणो बली
सर्वोपकरणो बली। मर्महीने यथा सन्ने देशेऽन्यां व्यधयेत् शिराम्। मर्महीने यथा सन्ने देशेऽन्यां व्यधयेत् शिराम्। अथ स्निग्धतनुः सज्ज सर्वोपकरणो बली। अथ स्निग्धतनुः सज्ज सर्वोपकरणो बली। मर्महीने यथा सन्ने देशेऽन्यां व्यधयेत् शिराम्। अथ स्निग्धतनुः सज्ज सर्वोपकरणो बली। मर्महीने यथा सन्ने देशेऽन्यां व्यधयेत् शिराम्। अथ स्निग्धतनुः सज्ज सर्वोपकरणो बली। कृतस्वस्य रसान्न प्रतिभोजितः। रसान्न प्रतिभोजितः। अग्नितापातपस्विन्नः जानूच्चासनसंस्थितः। कृतस्वस्य यनः स्निग्धरसान्न प्रतिभोजितः। कृतस्वस्य यनः स्निग्धरसान्न प्रतिभोजितः। अग्नितापातपस्विन्नो जानूच्चासनसंस्थितः। अग्नितापातपस्विन्नो जानूच्चासनसंस्थितः। कृतस्वस्य यनः स्निग्धरसान्न प्रतिभोजितः। अग्नितापातपस्विन्नो जानूच्चासनसंस्थितः। कृतस्वस्य यनः स्निग्धरसान्न प्रतिभोजितः। अग्नितापातपस्विन्नो जानूच्चासनसंस्थितः। मृदुपट्टात्तकेशान्तः जानुस्थापितकूर्परः। मुष्टिभ्यां वस्त्रगर्भाभ्यां मन्ये गाढं निपीडयेत्। मृदुपट्टात्तकेशान्तो जानुस्थापितकूर्परः। मुष्टिभ्यां वस्त्रगर्भाभ्यां मन्ये गाढं निपीडयेत्। मृदुपट्टात्तकेशान्तो जानुस्थापितकूर्परः। मुष्टिभ्यां वस्त्रगर्भाभ्यां मन्ये गाढं निपीडयेत्। मृदुपट्टान्तकेशान्तो जानुस्थापितकूर्परः। मुष्टिभ्यां वस्त्रगर्भाभ्यां मन्ये गाढं निपीडयेत्। दन्तप्रपीडनोत्कासगण्डाध्मानानि चाचरेत्। पृष्ठतो यन्त्रयेच्चैनं वस्त्रमावेष्टयन्नरः। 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 कन्धरायां परिक्षिप्य न्यस्यान्तर्वामतर्जनीम्। एषोऽन्तर्मुखवर्ज्यानां शिराणां यन्त्रणे विधिः। कन्धरायां परिक्षिप्य न्यस्यान्तर्वामतर्जनीम्। एषोऽन्तर्मुखवर्ज्यानां शिराणां यन्त्रणे विधिः। कन्धरायां परिक्षिप्य न्यस्यान्तर्वामतर्जनीम्।
एषोऽन्तर्मुखवर्ज्यानां शिराणां यन्त्रणे विधिः कन्धरायां परिक्षिप्य न्यस्यान्तर्वामतर्जनीम् एषोऽन्तर्मुखवर्ज्यानां शिराणां यन्त्रणे विधिः ततो मध्यमयाङ्गुल्या वैद्योऽङ्गुष्ठविमुक्तया ताडयेदुत्थितां ज्ञात्वा स्पर्शाद्वाङ्गुष्ठपीडनैः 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 कुठार्यालक्षयेन्मध्ये वामहस्तगृहीतया फलोद्देशे सुनिष्कम्पं शिरां तद्वच्च मोक्षयेत् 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 ताडयन् पीडयंश्चैनां विध्येद्व्रीहिमुखेन तु अङ्गुष्ठेनोन्नमय्याग्रे नासिकामुपनासिकाम् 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 अभ्युन्नतविदष्टाग्र जिह्वस्याधस्तदाश्रयाम् यन्त्रयेत्स्तनयोरूर्ध्वम् ग्रीवाश्रितशिराव्यधे अभ्युन्नतविदष्टाग्र जिह्वस्याधस्तदाश्रयाम् यन्त्रयेत्स्तनयोरूर्ध्वम् ग्रीवाश्रितशिराव्यधे अभ्युन्नतविदष्टाग्र जिह्वस्याधस्तदाश्रयाम्
यन्त्रयेत्स्तनयोरूर्ध्वं ग्रीवाश्रितशिराव्यधे अभ्युन्नतविदष्टाग्रजिह्वस्याधस्तदाश्रयाम् यन्त्रयेत्स्तनयोरूर्ध्वं ग्रीवाश्रितशिराव्यधे पाषाणगर्भहस्तस्य जानुस्थे प्रसृते भुजे कुक्षेरारभ्य मृदिते विद्येद्बद्धोर्ध्वपट्टके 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 विद्येधस्तशिराम्बाहौ अनाकुञ्चितकूर्परे बद्ध्वा सुखोपविष्टस्य मुष्टिमङ्गुष्ठगर्भिणम् विद्येधस्तशिराम्बाहवनाकुञ्चितकूर्परे बद्ध्वा सुखोपविष्टस्य मुष्टिमङ्गुष्ठगर्भिणम् विद्येधस्तशिराम्बाहवनाकुञ्चितकूर्परे बद्ध्वा सुखोपविष्टस्य मुष्टिमङ्गुष्ठगर्भिणम् विद्येधस्तशिराम्बाहवनाकुञ्चितकूर्परे बद्ध्वा सुखोपविष्टस्य मुष्टिमङ्गुष्ठगर्भिणम् ऊर्ध्वं वेध्यप्रदेशाच्च पट्टिकां चतुरङ्गुले विद्येदालम्बमानस्य बाहुभ्यां पार्श्वयोः शिराम् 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 प्रहृष्टे मेहने जङ्घा शिरां जानुन्यकुञ्चिते पादे तु सुस्थिते धस्तात् जानुसन्धेर्निपीडिते प्रहृष्टे मेहने जङ्घा शिरां जानुन्यकुञ्चिते पादे तु सुस्थिते धस्तात् जानुसन्धेर्निपीडिते प्रहृष्टे मेहने जङ्घा शिरां जानुन्यकुञ्चिते पादे तु सुस्थिते धस्तात् जानुसन्धेर्निपीडिते प्रहृष्टे मेहने जङ्घा शिरां जानुन्यकुञ्चिते पादे तु सुस्थिते धस्तात् जानुसन्धेर्निपीडिते गाढं कराभ्यामागुल्फं चरणे तस्य चोपरि द्वितीये कुञ्चिते किञ्चित्
द्वितीये कुञ्चिते किञ्चित् आरूढे हस्तवत्ततः गाढं कराभ्यामागुल्फं चरणे तस्य चोपरि द्वितीये कुञ्चिते किञ्चिदारूढे हस्तवत्ततः गाढं कराभ्यामागुल्फं चरणे तस्य चोपरि द्वितीये कुञ्चिते किञ्चिदारूढे हस्तवत्ततः गाढं कराभ्यामागुल्फं चरणे तस्य चोपरि द्वितीये कुञ्चिते किञ्चिदारूढे हस्तवत्ततः बद्ध्वा विद्येत्सिरामित्थम् अनुक्तेष्वपि कल्पयेत् तेषु प्रदेशेषु तत्तद्यन्त्रमुपायवित् बद्ध्वा विद्येत्सिरामित्थमनुक्तेष्वपि कल्पयेत् तेषु प्रदेशेषु तत्तद्यन्त्रमुपायवित् बद्ध्वा विद्येत्सिरामित्थमनुक्तेष्वपि कल्पयेत् तेषु प्रदेशेषु तत्तद्यन्त्रमुपायवित् बद्ध्वा विद्येत्सिरामित्थमनुक्तेष्वपि कल्पयेत् तेषु प्रदेशेषु तत्तद्यन्त्रमुपायवित् मांसले निक्षिपेद्देशे व्रीह्यास्यं व्रीहिमात्रकम् यवार्धमस्नामुपरि शिरां विध्यन् कुठारिकाम् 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 सम्यग्विद्धास्रवेद्धाराम् यन्त्रे मुक्ते तु न स्रवेत् अल्पकालं वहत्यल्पम् दुर्विद्धा तैलचूर्णनैः सम्यग्विद्धास्रवेद्धारां यन्त्रे मुक्ते तु न स्रवेत् अल्पकालं वहत्यल्पं दुर्विद्धा तैलचूर्णनैः सम्यग्विद्धास्रवेद्धारां यन्त्रे मुक्ते तु न स्रवेत् अल्पकालं वहत्यल्पं दुर्विद्धा तैलचूर्णनैः सम्यग्विद्धास्रवेद्धारां यन्त्रे मुक्ते तु न स्रवेत् अल्पकालं वहत्यल्पं दुर्विद्धा तैलचूर्णनैः सशब्दमतिविद्धातु स्रवेद्दुःखेन धार्यते भीमूर्च्छायन्त्रशैथिल्य कुण्ठशस्त्रातितृप्तयः सशब्दमतिविद्धातु स्रवेद्दुःखेन धार्यते भीमूर्च्छायन्त्रशैथिल्य कुण्ठशस्त्रातितृप्तयः सशब्दमतिविद्धातु स्रवेद्दुःखेन धार्यते
धीमूर्च्छायन्त्रशैथिल्यकुण्ठशस्त्रातितृप्तयः सशब्दमतिविद्धातु स वेद्दुःखेन धार्यते धीमूर्च्छायन्त्रशैथिल्यकुण्ठशस्त्रातितृप्तयः क्षामत्ववेगितास्वेदाः रक्तस्याश्रुतिहेतवः असम्यगस्रे स्रवति वेलव्योषनिशानतैः क्षामत्ववेगितास्वेदा रक्तस्याश्रुतिहेतवः असम्यगस्रे स्रवति वेलव्योषनिशानतैः क्षामत्ववेगितास्वेदा रक्तस्याश्रुतिहेतवः असम्यगस्रे स्रवति वेलव्योषनिशानतैः क्षामत्ववेगितास्वेदा रक्तस्याश्रुतिहेतवः असम्यगस्रे स्रवति वेलव्योषनिशानतैः सागारधूमलवण तैलैर्दिह्याच्छिरामुखम् सम्यक् प्रवृत्ते कोष्णेन तैलेन लवणेन च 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 अग्रे स्रवति दुष्टास्रम् कुसुम्भादिव पीतिका सम्यक् श्रुत्वा स्वयं तिष्ठेत् शुद्धं तदिति नाहरेत् अग्रे स्रवति दुष्टास्रम् कुसुम्भादिव पीतिका सम्यक् श्रुत्वा स्वयं तिष्ठेत् शुद्धं तदिति नाहरेत् अग्रे स्रवति दुष्टास्रम् कुसुम्भादिव पीतिका सम्यक् श्रुत्वा स्वयं तिष्ठेत् शुद्धं तदिति नाहरेत् अग्रे स्रवति दुष्टास्रम् कुसुम्भादिव पीतिका सम्यक् श्रुत्वा स्वयं तिष्ठेत् शुद्धं तदिति नाहरेत् यन्त्रं विमुच्य मूर्च्छायां वीजिते व्यजनैः पुनः श्रावयेन्मूर्च्छति पुनः त्वपरेद्युस्त्र्यहेऽपि वा यन्त्रं विमुच्य मूर्च्छायां वीजिते व्यजनैः पुनः श्रावयेन्मूर्च्छति पुनस्त्वपरेद्युस्त्र्यहेऽपि वा यन्त्रं विमुच्य मूर्च्छायां वीजिते व्यजनैः पुनः श्रावयेन्मूर्च्छति पुनस्त्वपरेद्युस्त्र्यहेऽपि वा यन्त्रं विमुच्य मूर्च्छायां वीजिते व्यजनैः पुनः श्रावयेन्मूर्च्छति पुनस्त्वपरेद्युस्त्र्यहेऽपि वा वाताच्छ्यावारुणं रूक्षं वेगस्राव्यच्छफेनिलम् पित्तात् पीतासितं विस्रम् अस्कन्ध्यौष्ण्यात् स चन्द्रिकम्
वाताच्छ्यावारुणं रूक्षं वेगस्राव्यच्छभेनिलम् वाताच्छ्यावारुणं रूक्षं वेगस्राव्यच्छभेनिलम् पित्तात् पीतासितं विश्रमस्कन्ध्यौष्ण्यात् सचन्द्रिकम् पित्तात् पीतासितं विश्रमस्कन्ध्यौष्ण्यात् सचन्द्रिकम् वाताच्छ्यावारुणं रूक्षं वेगस्राव्यच्छभेनिलम् पित्तात् पीतासितं विश्रमस्कन्ध्यौष्ण्यात् सचन्द्रिकम् वाताच्छ्यावारुणं रूक्षं वेगस्राव्यच्छभेनिलम् पित्तात् पीतासितं विश्रमस्कन्ध्यौष्ण्यात् सचन्द्रिकम् कफात् स्निग्धमसृक्पाण्डु तन्तुमत्पिच्छिलं घनं संसृष्टलिङ्गं संसर्गात् त्रिदोषं मलिनाविलम् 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 अशुद्धौ बलिनोऽप्यस्रं न प्रस्थात् श्रावयेत्परम् अतिश्रुतौ हि मृत्युः स्यात् दारुणा वाचलामयाः अशुद्धौ बलिनोऽप्यस्रं न प्रस्थात् श्रावयेत्परम् अतिश्रुतौ हि मृत्युः स्यात् दारुणा वाचलामयाः अशुद्धौ बलिनोऽप्यस्रं न प्रस्थात् श्रावयेत्परम् अतिश्रुतौ हि मृत्युः स्यात् दारुणा वाचलामयाः अशुद्धौ बलिनोऽप्यस्रं न प्रस्थात् श्रावयेत्परम् अतिश्रुतौ हि मृत्युः स्यात् दारुणा वाचलामयाः तत्राभ्यङ्गरसक्षीर रक्तपानानि भेषजम् श्रुते रक्ते शनैर्यन्त्रम् अपनीय हिमाम्बुना तत्राभ्यङ्गरसक्षीर रक्तपानानि भेषजम् श्रुते रक्ते शनैर्यन्त्रमपनीय हिमाम्बुना तत्राभ्यङ्गरसक्षीर रक्तपानानि भेषजम् श्रुते रक्ते शनैर्यन्त्रमपनीय हिमाम्बुना तत्राभ्यङ्गरसक्षीर रक्तपानानि भेषजम् श्रुते रक्ते शनैर्यन्त्रमपनीय हिमाम्बुना प्रक्षाल्य तैलप्लोताक्तं बन्धनीयं सिरामुखम् अशुद्धं श्रावयेद्भूयः सायमह्न्यपरेऽपि वा प्रक्षाल्य तैलप्लोताक्तं बन्धनीयं सिरामुखम् अशुद्धं श्रावयेद्भूयः सायमह्न्यपरेऽपि वा प्रक्षाल्य तैलप्लोताक्तं बन्धनीयं सिरामुखम् अशुद्धं श्रावयेद्भूयः सायमह्न्यपरेऽपि वा प्रक्षाल्य तैलप्लोताक्तं बन्धनीयं सिरामुखम्
अशुद्धं श्रावयेद्भूयः सायमह्न्यपरेऽपि वा। स्नेहोपस्कृतदेहस्य पक्षाद्वा भृशदूषितम् किञ्चिद्हि शेषे दुष्टाश्रे नैव रोगोऽति वर्तते स्नेहोपस्कृतदेहस्य पक्षाद्वा भृशदूषितम् किञ्चिद्हि शेषे दुष्टाश्रे नैव रोगोऽति वर्तते स्नेहोपस्कृतदेहस्य पक्षाद्वा भृशदूषितम् किञ्चिद्हि शेषे दुष्टाश्रे नैव रोगोऽति वर्तते स्नेहोपस्कृतदेहस्य पक्षाद्वा भृशदूषितम् किञ्चिद्हि शेषे दुष्टाश्रे नैव रोगोऽति वर्तते सशेषमप्यतोधार्यम् न चातिश्रुतिमाचरेत् हरेच्छृङ्गादिभिः शेषम् प्रसादमथवा नयेत् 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 शीतोपचारपित्तास्र क्रियाशुद्धिविशोषणैः दुष्टं रक्तमनुद्रिक्तम् एवमेव प्रसादयेत् शीतोपचारपित्तास्र क्रियाशुद्धिविशोषणैः दुष्टं रक्तमनुद्रिक्तमेवमेव प्रसादयेत् शीतोपचारपित्तास्र क्रियाशुद्धिविशोषणैः दुष्टं रक्तमनुद्रिक्तमेवमेव प्रसादयेत् शीतोपचारपित्तास्र क्रियाशुद्धिविशोषणैः दुष्टं रक्तमनुद्रिक्तमेवमेव प्रसादयेत् रक्ते त्वतिष्ठति क्षिप्रम् स्तम्भनीमाचरेत् क्रियाम् रोधप्रियङ्गुपत्तङ्गमाशयष्ट्याह्वगैरिकैः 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 मृत्कपालाञ्जनक्षौममषीक्षीरित्वगङ्कुरैः विचूर्णयेद्व्रणमुखम् पद्मकादिहिमम् पिबेत् मृत्कपालाञ्जनक्षौममषीक्षीरित्वगङ्कुरैः
क्षीरित्वगङ्कुरैः विचूर्णयेद्व्रणमुखं पद्मकादिहिमं पिबेत् विचूर्णयेद्व्रणमुखं पद्मकादिहिमं पिबेत् मृत्कपालाञ्जनक्षौममषी क्षीरित्वगङ्कुरैः विचूर्णयेद्व्रणमुखं पद्मकादिहिमं पिबेत् मृत्कपालाञ्जनक्षौममषी क्षीरित्वगङ्कुरैः विचूर्णयेद्व्रणमुखं पद्मकादिहिमं पिबेत् तामेव वासिरां विद्येत् तामेव वासिरां विद्येत् व्यधात् तस्मादनन्तरं शिरामुखं वा त्वरितं दहेत् तप्तशलाकया तामेव वासिरां विद्येत् व्यधात् तस्मादनन्तरं शिरामुखं वा त्वरितं दहेत् तप्तशलाकया तामेव वासिरां विद्येत् व्यधात् तस्मादनन्तरं शिरामुखं वा त्वरितं दहेत् तप्तशलाकया तामेव वासिरां विद्येत् व्यधात् तस्मादनन्तरं शिरामुखं वा त्वरितं दहेत् तप्तशलाकया उन्मार्गगायन्त्रनिपीडनेन स्वस्थानमायान्ति पुनर्न यावत् दोषाः प्रदुष्टा रुधिरं प्रपन्नाः तावद्धिताहारविहारभाक् स्यात् उन्मार्गगायन्त्रनिपीडनेन स्वस्थानमायान्ति पुनर्न यावत् दोषाः प्रदुष्टा रुधिरं प्रपन्नास्तावद्धिताहारविहारभाक् स्यात् उन्मार्गगायन्त्रनिपीडनेन स्वस्थानमायान्ति पुनर्न यावत् दोषाः प्रदुष्टा रुधिरं प्रपन्नास्तावद्धिताहारविहारभाक् स्यात् उन्मार्गगायन्त्रनिपीडनेन स्वस्थानमायान्ति पुनर्न यावत् दोषाः प्रदुष्टा रुधिरं प्रपन्नास्तावद्धिताहारविहारभाक् स्यात् नात्युष्णशीतं लघुदीपनीयं रक्ते पनीते हितमन्नपानं तदा शरीरं ह्यनवस्थितासृक् अग्निर्विशेषादिति रक्षितव्यः नात्युष्णशीतं लघुदीपनीयं रक्ते पनीते हितमन्नपानं तदा शरीरं ह्यनवस्थितासृगग्निर्विशेषादिति रक्षितव्यः नात्युष्णशीतं लघुदीपनीयं रक्ते पनीते हितमन्नपानं तदा शरीरं ह्यनवस्थितासृगग्निर्विशेषादिति रक्षितव्यः नात्युष्णशीतं लघुदीपनीयं रक्ते पनीते हितमन्नपानं तदा शरीरं ह्यनवस्थितासृगग्निर्विशेषादिति रक्षितव्यः प्रसन्नवर्णेन्द्रियमिन्द्रियार्थान् इच्छन्तमव्याहतपक्रवेगं सुखान्वितं पुष्टिबलोपपन्नं विशुद्धरक्तं पुरुषं वदन्ति
प्रसन्नवर्णेन्द्रियमिन्द्रियार्थानिच्छन्तमव्याहतपत्रवेगम् प्रसन्नवर्णेन्द्रियमिन्द्रियार्थानिच्छन्तमव्याहतपत्रवेगम् सुखान्वितम् पुष्टिबलोपपन्नम् विशुद्धरक्तम् पुरुषम् वदन्ति सुखान्वितम् पुष्टिबलोपपन्नम् विशुद्धरक्तम् पुरुषम् वदन्ति प्रसन्नवर्णेन्द्रियमिन्द्रियार्थानिच्छन्तमव्याहतपत्रवेगम् सुखान्वितम् पुष्टिबलोपपन्नम् विशुद्धरक्तम् पुरुषम् वदन्ति प्रसन्नवर्णेन्द्रियमिन्द्रियार्थानिच्छन्तमव्याहतपत्रवेगम् सुखान्वितम् पुष्टिबलोपपन्नम् विशुद्धरक्तम् पुरुषम् वदन्ति इति श्रीवैद्यपतिसिंहगुप्तसूनुश्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायाम् सूत्रस्थाने शिराव्यधविधिर्नाम 27.